एव तावद्भवति दुर्वर्ण तत्र दुर्वर्ण इत्युक्ते सति दुः अर्थात् सविसर्गः दुर्गाबीजम् तदनन्तरं वैरष्टदलं पदमं षड्दलं विलिख्य तस्य परितः दुर्वर्णम् अस्त्र तत्र दु अत्राय अस्त्राय फट् इति लिखित्वा तदनन्तरम् अष्टदलपदमं लिखेत् अष्टदलपदमस्य प्रोक्तलक्षणलक्षितम् अत्र पीठं यजेत मन्त्री क्रमात् स नवशक्तिकम् अष्टदलपदमं विलिख्य नवशक्तिकं पीठं कथं यजेत तो तत्र अष्टदलपदमं विलिख्य एकं पदमं तत्र पदमस्य बहिः एका शक्तिः अर्च्यते अष्टदलेषु जया विजया भद्रा भद्रकाली सुमुखी सुदुर्मुखी व्याघ्रसिंहमुखी दुर्गा त्रिष्टुप् आहते का विजया द्वितीया जया विजया भद्रा भद्रकाली सुदुर्मुखी व्याघ्रमुखी सिंहमुखी दुर्गा त्रिष्टुप् एतान् आहत्य नवशक्तीनाम् अष्टकोणे अष्टदले पूजनं विधाय एका शक्तिः बहिः समर्च्यते तत्राधाय घटं गप्यर्क्वाथमूत्रपयोम्भसाम् घटं गव्य पंचगव्यं क्वाथ वर्णाक्षर औषधीनां क्वाथं गोमूत्र पयः दुग्धम् अम्भसां जलेन तं घटं पूर्य एकेन पूर्णं कृत्वा आवाह्य च विभावसुं तस्याभ्यन्तरे विभावसुः अग्निः आवाहयेत विभावसुं आवाहयेत विभावसुं च आवास्य सूर्यम् आवाह्य तत्र भगवत्याः पूजनं कुर्यते हृदयादि भिः तत्र हृदयमन्त्रं पुरा अस्य अध्ययनं जातं जातवेदसे सुनवां हृदयः सोमरात्ये तु शिरसि निदहाति वेद शिखायै सः पर्षदति कवचाय हुं पर्षदति दुर्गाणि विश्वा शिखायै वषट् नाभैव सिन्धुं शिखायै वषट् नेत्रत्रयाय वषट् दुरिताद्यग्निः अस्त्राय फट् एवं षडङ्गमन्त्रैः जातवेदस इत्यस्य त्रिष्टुपर्जस्य षडङ्गमन्त्राणां तत्र पूजनं कुर्यात् मूर्तिः अभ्यर्चयेत अग्नेः जातवेदादिकाः क्रमात् पृथिव्यं वो अनलेराना पठ्यताम् इडा इति तस्य विच्छेदः एवं भविष्यति पृथिव्यं नलेरान इडा पृथिवी अप जलम पृथिवी अप जल अनल जल इडा जलेरान आत्मने पदसंयुतां तत् पृथिव्यात्मने नमः अवात्मने नमः अच्छा एतेषाम् अग्नि एरान इत्यनेन एतेषां बीजमन्त्राणां संकेतः वर्तते पृथिव्यात्मने नमः अवात्मने नमः वह्न्यात्मने नमः वायुआत्मने नमः और निवृत्ति तो षट्कोणेषु एतान् लिखित्वा तदनन्तरम् अस्य बहिः येषां पंचमहाभूतानां कलानाम् अर्चनं कुर्यात् अर्चनं तत्र निवृत्ति प्रतिष्ठा विद्या शान्तिः अग्रे पठ्यते दिक्षु एका संख्या अर्थे दिक्सु कोणेषु निवृत्त्या दीर्घेदाक्रमं दिक्वेकादश संख्या सूर्यारुणाद्या वर्णप्रत्यया लोकपालस्तव्येतो वृद्धि विधि नेति समर्थे जागता तपनी वेद गर्भाधान रूपिणौ स्वेन्दुखंडा शुंभहंत्री स्तनवत्कारणी तथा प्रतीकस्य श्रूयतां वर्णशक्तीनां प्रथमाक्षरम् आदाय त्रिष्टु ये जातवेदसमन्त्रः निष्पाद्यते कथं जागृता इत्यस्य जा तपनी इत्यस्य तकारः वेदगर्भा इत्यस्य वे दहनरूपिणी इत्यस्मात् दकारः सेन्दुखण्डा इत्यस्मात् से एक सेकारः शुंभहंत्री इत्यस्य शुकारः जागृता स्तपनी वेदगर्भा दहनरूपा सेन्दुरूपा इत्यादीनां
प्रथमाक्षराणि आदाय कति भवन्ति 40 युताः। धुर्या दुर्विशः ये अस्मिन् संक्षेपेण क्रियते, ये तो एकवारम् अस्य प्रसङ्गः पूर्वमपि अस्माभिरधीतम्। तो एतासां शक्तीनां दुर्विशः रिदंसा तापहारिणी त्यक्तदोषा निसपदना अनेन जातवेदसे सुनुवां सोममराति इति मन्त्रस्य एतेषाम् एकैकस्य शक्तेः प्रथमाक्षरम् आदाय 44 वर्णयुता जातवेदसमन्त्रः निष्पाद्यते। तो एतासाम् अभिधानं भवति अक्षर वर्णाक्षर शक्तयः। अनेन ये पुरा यत् कुंभ तत्र मण्डलं निर्माय तस्योपरि घटादिकं स्थापितम् आसीत्, तेन अम्बसा तेन जलेन अभिषिच्य पुनः शिष्यं कुंभादीन् गुरुराहरेत्। गुरुः शिष्यम् अभिषिच्य कुंभादीन् आहरेत्, अर्थात् कुंभम् आयच्छेत्। शिष्यम् अपि तस्मिन् यन्त्रे उपावेश्य ईदृशं यन्त्रमारुह्य जपेत् शिष्यः सुयन्त्रितः। यन्त्रः साध्याक्षरलिखितं दीक्षकाक्षर अभिधानं विलिख्य तस्य परितः सम्पुटीकृत्य तदनन्तरं षडक्षर तस्य बहिः अष्टादलं नवशक्तीनाम् अर्चनम् ईदृशं यन्त्रं निर्माय यत्र यादृशे यन्त्रे घटं स्थापितम् आसीत् तादृशम् एव यन्त्रं निर्माय तस्योपरि शिष्यम् उपावेशयेत्। तं शिष्यम् उपावेश्य गुरुः तस्य अभिषेकादिकं कुर्यात्। ये दीक्षाविधानं गुरूणां कृते प्रोक्तं। गुरुभ्यः एवं करणीयम्। उत्तिष्ठिवो लक्षणम्। एवं गृहीतमन्त्रस्य यद्वा एवं दीक्षितेन शिष्येन विहितपुरुषकरणेन यत् अग्रे वक्ष्यमाणकाम्यकर्मादीनि अनुष्ठीयन्ते तस्य एव सिद्धयः सम्भवन्ति। स्वयं गृहीतमन्त्रेण क्लिश्यन्ते स्वल्पबुद्धयः। स्वयं पुस्तकादिभ्यः अधीत्य ये मन्त्रान् जप्तुमारभन्ति तेषां श्रम एव केवलम्। तो दीक्षक इसी मध्यशक्ता वाक्यादिकं लिखेत् शक्य इति दृष्टुवेत्यर्थी विवरणकारेण दीक्षक इत्यस्य अर्थः नैव कृतं। यतोहि दीक्षा इति दीक्षः भवति यस्य दीक्षा भवति, दीक्षकः भवति यः यस्य दीक्षा भवति। अत्र दीक्षकः गुरुः और शिष्यः यादृशे यन्त्रे उपावेश्यते तत्र भविष्यति। मन्ये शिष्य उल्लेखं शिष्यस्य नाम उल्लेखं कृत्वा और रिल्लेखया तं सम्पुटीकृत्य और दुवर्णेन अस्त्रपूर्वं तस्य षड्कोणं निर्माय पश्चात् अष्टदलं निर्माय तत्र अष्टशक्तीनां नवशक्तीनाम् अर्चनादिकं विधाय शिष्यस्य अभिषेकं कुर्यात्। अभिषिच्य पुनः शिष्यं कुम्भादीन् गुरुराहरेत्। पुनः नाम अत्र द्वित्रिः कुम्भेभ्यः विशेषणं क्रियते। यद्वा खारी तोय परिमित खारी नाम भवति ये द्रोण यस्मिन् एक द्रोण परिमितं जलं यस्मिन् सम्प्रियते घट तेन शिष्यम् अभिषिञ्चेत्। तत्र मन्त्राणां क्वचित् मन्त्रेण अभिमन्त्रिते सति बहूनां अष्टकुम्भेभ्यः यद्वा नवकुम्भेभ्यः अभिषेकः क्रियते। अतएव कुम्भादीन् गुरुवाहरे यद्वा प्रति अक्षरमन्त्रेभ्यः देवीनाम् एकैकस्मिन् कलशम् आदाय तेन ईदृशं यन्त्रमारुह्य जपेत् शिष्यं सुयन्त्रितं। शिष्यः सुयन्त्रितः जपेत् शिष्यः। अत्र जपप्रसङ्गेऽपि यन्त्रं निर्माय तस्योपरि शिष्यः स्थित्वा जातवेदसमन्त्रस्य मन्त्राक्षरसहस्रं तु मन्त्राक्षरसहस्रम् अस्मिन् पक्षे 44 सहस्रमन्त्रं सिद्ध्यर्थं गुरुसन्निधौ 44 सहस्रमन्त्रं जपेत। सर्वजापेषु चाग्नेय्या गायत्र्या द्विगुणो जपः कर्तव्यो वाञ्छितावाप्त्यै रक्षायै सर्वसिद्धये। सर्वजाप्येषु आग्नेयाः गायत्र्या द्विगुणो जपः। आग्नेयः अस्यैव नाम आग्नेयः। सर्वकार्येषु
अत्र सर्वकार्येषु इति सर्वजापेषु, सर्वजापेषु आग्नेया, आग्नेया गायत्री त्रिष्टुपमन्त्रः आग्नेया गायत्री इति नामधेयः भवति। द्विगुणितं कलौ द्विगुणितं मन्यते, द्विगुणितं जप्यते। ब्राह्मणादिभिः द्विगुणितं, क्षत्रियादिभ्यः त्रिगुणितं, वैश्येन चतुर्गुणितं। तो ब्राह्मणेन द्विगुणितं जपः क्रियते। सर्वजापेषु चाग्नेया गायत्र्या द्विगुणो जपः। तो आग्नेया गायत्री मन्ये जातवेदसमन्त्र एव आग्नेया यद्वा गायत्र्या च, गायत्र्यापि द्विगुणितम् और अस्यापि त्रिष्टुपगायत्री, अस्य त्रिष्टुपगायत्री इत्यपि केषाञ्चित् मध्ये अस्यैव नाम त्रिष्टुपगायत्री भवति। इहापि गायत्री छन्दो विधानान्नेति चेत् न चेतो अर्पणनिगदा तथा हि दर्शनम्। अत्र छन्दः इत्यस्य गायत्री छन्द इत्यस्य विवक्षा नास्ति, यतोहि अस्य त्रिष्टुप् जातवेदसमन्त्रस्यपि गायत्री यद्वा आग्नेय गायत्री इति अपरपर्यायः वर्तते। कर्तव्यो वाञ्छितावाप्त्यै रक्षायै कार्यसिद्धये अस्य सर्वजापेषु आग्नेया गायत्र्या वाञ्छितार्थसिद्ध्यर्थं, रक्षार्थं, कार्यसिद्ध्यर्थं तिल आज्य राजी, राजी भवति रायी इति अपभ्रंशे, तिलेभ्यः रायी इति सर्षपेभ्यः आज्य, आज्य अनल, आजी और क्षीर, क्षीरवृक्षाणां इधमकाष्ठेन हविषा आज्येन सर्भिः सिक्तैः, आज्यसिक्तैः सर्भिः सिक्तैः इधमकाष्ठेभ्यः क्रमात् होमः साधयेत्। येषां क्रमात् एकैकं कृत्वा यद्वा आहत्य केवलं प्रतिद्रव्येण ईप्सितं साधयेत्। चत्वारिंशच्च चतुश्शतसमन्वितं चतुस्सहस्रसंयुतं प्रोक्तेर्द्रव्यैरुदक्रिया। चतुस्सहस्र चतुश्शत चतुश्चत्वारिंशत् संख्या अस्य होमः भवति। तो एवं संसिद्धमन्त्रस्य स्युरस्त्राद्याः क्रियामता अस्य रक्षण अस्त्रादिक्रिया रक्षणादिक्रिया अस्य तो अस्त्रक्रिया भवति। यथा पुरा विलोमपाठः प्रोक्तं गायत्र्यापि यथा अस्त्र गायत्री ब्रह्मास्त्रं भवति तया दशो प्रणो यो योधि इत्यस्मादारभ्य तु वि स तत् सा वीदु तु वि स तत्तु वि स तत् स्वाभुव भू एवं भवति। ये ब्रह्मास्त्र विद्या अस्य साधनं विजने गत्वा मोटकादिकं धृत्वा और मोटके मोटकं निबध्य एकस्मिन् कुशा इत्यादिभिः रक्षादिकं विधाय लक्षद्वयम् अस्य जप्ते सति ब्रह्मास्त्रं सिद्ध्यति। यते ये सांख्यान तंत्रोक्तं यद् ये किं भवति बगलामुखी तत्त्वतीव अर्वाचीनं तस्मिन् नास्ति किमपि तस्य शास्त्रमूलकत्वं नास्ति। केवलं सांख्यानतन्त्रे तत्र बगलामुखी महाविद्यायाः निरूपणं वर्तते, किन्तु वास्तविकी ब्रह्मास्त्रविद्या भवति विलोमगायत्री। तद्वदि इहापि जातवेदसमन्त्रस्य विपरीतं जप्त्वा किं भवति अस्त्रमन्त्रम्, अस्य अस्त्रं साधयेत्। विलोमपाठो वर्णानाम् अस्त्रमाहुः मनीषिणः। पादाष्टकमिदं विद्यात् अष्टांगो मनुस्वयं जप्तु कामो मनन्तेदं पादांस्तु प्रतिलोमतः जपेत् तथा हि मन्त्रोऽयं क्षाल्यते दुष्टदूषितः। अत्र अष्टपादौ अष्टाक्षराणाम् अष्टांगमनुः यदि कश्चित् जप्तुमिच्छति तेन विलोमतः पादानां पाठः क्रियते। नावेव दुरितात्यग्निः नावेव सिन्धुं यदा दुरित अग्निः दुरितात् सिन्धुं नावेव एवं विपरीत अक्षरशः भवति। गायत्र्याः भवति ब्रह्मदण्डः, अस्य नाम तन्त्रेषु दण्ड इति नाम भवति। विपरीतं ये आदौ पदशः विपरीतं जप्त्वा भवति ब्रह्मदण्डः और अक्षरशः कृते सति भवति ब्रह्मास्त्रम्। तो एवं सिद्धमन्त्रः विधिवत् गुरुणा सकाशात् लब्धदीक्षः और विहितपुरुषचरणः
यदि अस्त्रम् इच्छति तेन अक्षरशः विलोमजपः करणीयं। यः अस्य दुष्टदूषितं यन्त्रस्य शोधनम् इच्छति, मन्त्रस्य शोधनम् इच्छति, तेन अस्य पादान् प्रतिलोमतः पादानां जपः करणीयः। ये दुष्ट पंचविंशति प्रकाराः दुष्टाः भवन्ति। तो येषां मन्त्राणां दूषणं पदशः विपरीतं जप्ते सति तत्सर्वं नश्यति। अग्रे अस्मिन् पटले प्रपञ्चसारसङ्ग्रहस्य संग्रहे अस्य विस्तरः वर्तते। 59 षट्कर्णको मन्त्रः त्रस्तस्यादधिकैर्जपैः। तो षट्कर्णकः मन्त्रः भवति भिन्नम्। तत्र आख्यायिकापि वर्तते। षट्कर्ण, गुरुकर्णम् और शिष्यकर्णम्। यदि तृतीयः कश्चित् अपि जो मन्त्रं जानाति तेन मन्त्रः भिन्नं मन्यते। मन्त्रस्य भिन्नं भिन्नं मन्त्रं, षट्कर्णकः मन्त्रः भिन्नः। गुरुशिष्यव्यतिरिक्तेन केनापि यदि मन्त्रः अधिगम्यते तद्भवति भिन्नः। मन्त्रः त्रस्तस्यादधिकैर्जपैः। यदि प्रत्यहम् अधिकं जप्यते तेन मन्त्रः भीतः भवति। गर्वितः तु अवधिप्राप्तः। यस्य मन्त्रस्य अवधिप्राप्तः अविधिप्राप्तः इत्यपि भेदः, पाठभेदः वर्तते। गर्वितः अवधिप्राप्तः शत्रवो वैरिकोष्ठकः। पूर्वपृष्ठे वैरिकोष्ठेषु वैरिकोष्ठ तत्र नाम लिखित्वा तस्य मन्त्रात् बाहु पुच्छे यत्र वैरिकोष्ठानि भवन्ति तत्र स्थानां वर्णाक्षराणां यदि साध्य मन्त्रेण मन्त्राक्षरेभ्यः साध्यमन्त्राक्षरेभ्यः हरि इति स्थितिः प्राप्यते तत् भवति शत्रु। मन्त्रः अनुष्ठातु अनिष्टाय भवति। बाला लघु अक्षरा प्रोक्ता। मन्त्रे यदि कश्चित् अक्षरे न्यूनता स्यात् स मन्त्रः बालः मन्यते। गुरुवक्षरान्विता भवति यदि वृद्धिः स्यात् अधिकाक्षराः मन्त्रः वृद्धः। निर्जता कर्मबाहुल्यात् दशः सत्यवर्जिताः। कर्मबाहुल्यात् निर्जिताः और दशः। निर्जिता कर्मबाहुल्ये टिप्पण्यां लिखितं। यद्यपि मूले नास्ति तथापि मन्त्राणां यतो हि आगताः यदि पदशः विपरीतं जपेत् चेत् तेन मन्त्रगता दोषाः नश्यन्ति। के ते दोषाः इति विप्सा भवति इति शङ्का भवति। अत एव प्रपञ्चसारसङ्ग्रहस्य मन्त्राणां तत्र प्रोक्तानाम् अत्र उल्लेखः वर्तते टिप्पण्यां। 25 प्रकारदोषाः। अपूर्णा अत्र दशः सत्त्ववर्जिताः। कर्मबाहुल्यात् ये कर्म तत्र जपसम्बद्धि कर्मणामेव यावत् बाहुल्यं स्यात् और जप इत्यादीनां न्यूनता स्यात् ते निर्जिता। दशः सत्त्ववर्जिता। दशः सत्त्ववर्जिता। दशसत्त्ववर्जिता अपूर्णरूपा छिन्ना स्युः। ये मन्त्राः केचन मन्त्राः अपूर्णाः प्राप्यन्ते ते छिन्नाः मन्यन्ते। स्तम्भिता सानुनासिका। सः आनुनासिका अनुप्रतिज्ञान अनुनासिक्या पाणिनीया वर्तते तत्र छिन्नाः। यदि आनुनासिकानां सह ये मन्त्राः सन्ति ते छिन्नाः भवन्ति। अकाल विनियोगेन मूर्छिताः स्वापगाजपात्। अकाल विनियोगः तत्र प्रातः सन्ध्यायां विनियुज्यन्ते। मध्याह्नसन्ध्यायां सायंसन्ध्यायां तुरीयसन्ध्यायां यद्वा ये तत्र कालादिनिर्बन्धं विनैव देशकालकीर्तनं विना एव येषां विनियोगः भवति असमयेन ते मन्त्राः मूर्छिता मन्यन्ते। मूर्छिता स्वापगाजपात्। स्वापगाजपात् ये स्वमन्नेव जपेन विते मूर्छिताः। अकाल विनियोगेन मूर्छिता। स्वापगाजपात् मत्ताः पत्रेषु पठनात्।
ये मंत्रं सर्वादौ कंठस्थं न क्रियते केवलं पुस्तके लिखित्वा और पत्रे लिखित्वा तस्य जपेन तस्तम् अवलोक्य ये जपं कुर्वन्ति तादृशः मन्त्रः मत्तः मन्यते उन्मत्तः मन्यते द्वैर्वर्णैस्तुकीताः विज्ञैर्वर्णैः रे इति द्वैर्वर्णैः कीलिताः रुद्धा विसन्धिका प्राप्ता विसन्धिका रुद्धा प्राप्ता दुःखा प्राप्त दुःखाः वैर्यसमन्विता प्राप्त दुःखा खण्डीभूता अंशजपात् खण्डिताः अंगहीनाः अंशजपात् अंगहीनाः सत्त्वसंवृता अपूर्णेन उपदिष्टा ये हीनवीर्यासु ते वदा ये स्वयं मंत्रादिषु ये निम्बभ्यः दुष्टदत्तेभ्यः इति लिखितम् अन्यत्र कात्यायनी तन्त्रे दुष्टदत्ताः केवलं शिष्याणां वञ्चनाय तादृशः मन्त्रः क्वापि पुस्तकेषु ग्रन्थेषु परम्परायां वा न विद्यते तद्भवति अपूर्णदत्तः अपूर्णेन उपदिष्टा हीनवीर्य अपूर्णेन पूर्णाभिषेकरहितेन ये मंत्राः दीयन्ते ते अपूर्ण हीनवीर्याः सदा प्रयोगात् कुण्डस्त्वं तत् सदैव तेषां यदि प्रयोगः क्रियते तर्हि मन्त्राः कुण्डाः और अतिविलम्बितात् क्लिष्टता अतिविलम्बितात् क्लिष्टता इति क्लिष्टाः मन्त्राः क्लिष्टाः मन्यन्ते प्रलपनैर्जापात् प्रलपन जापात् द्विप्रकारे एकस्तु वैखर्याम् उच्चार्य और द्वितीयः रुग्णः इस प्रपंच सार संग्रहस्य ऊनविंशतितमे पटले पंचविंशति मंत्राणां दोषाः उल्लिख्यन्ते अत्र केचन दोषाः अन्यत्र तन्त्रेषु अपि दोषाः सन्ति ते दोषाः तेषु किञ्चित् भेदः अपि भवितुं शक्नोति रुग्णः प्रलपने जाते यथा भीतः त्रस्तः पीडितः कीलितः भिन्नः एतेषाम् अपि मन्त्राणां दूषणाः अन्यत्र भिन्नभिन्नतन्त्रेषु भिन्नतया प्रतिपाद्यन्ते रुग्णः जाप्याद् अन्यमन्त्रैः सह विलाः यदि अन्यमन्त्राणां सह एव जपः क्रियते तो आविलाः अर्थात् मलीमसाः अशुद्धाः भवन्ति उपेक्षा नास्थया अनास्थया उपेक्षिता मन्यन्ते जपात् वैषम्यात् अवमानिताः यदि जापात् वैषम्यं भवति जपे वैषम्यं तेन अवमानितः मन्त्रः अवमानितः भवति पंचविंशति उद्दिष्टा दोषास्तान् शमयेत् गुरुः पंचविंशति दोषाः मन्त्राणां भवन्ति तान् गुरुः शमयेत् तत्र योनिमुद्रा निबन्धनेन नादानुसन्धानेन शिष्ये मंत्रचैतन्य आधानेन एतेषां मन्त्राणां दोषाः नश्यन्ते। अच्छा तो ये अस्य अपरः अष्टांगो मनुस्तु इति अष्टमूर्तिभिः सह अष्टपादन्यासः सूचिताः जपे तथा हि मन्त्रोऽयं क्षाल्यते दुष्टदूषितः मन्त्रः यदि पादांस्तु विलोमतः जपेत विलोमतः पादानां जपः कथं स्यात् तद् अस्य भविष्यति जातवेदसे सर्वादौ किं निदहादिवेदः सनः पर्षदति दुर्गाणि विश्वा नावेव सिन्धुं दुरितात्यग्निः विलोमतः यदि पाठः भविष्यति विलोमतः पाठः एवं स्यात् दुरितात्यग्निः सिन्धु दुरितात्यग्निः दुर्गाणि विश्वा नावेव सनः पर्षदति निदहादिवेदः सोमवराति यतो जातवेदसे सुनवाम् एवं पदशः कृते सति यद् गुरुणा योनिमुद्रा निबन्धनेन अन्येन केनचित् प्रकारेण यदि मन्त्राणां शोधनं क्रियते दूषणं मन्त्राणां दूषणं निराक्रियते तस्य तदानीम् आवश्यकता नावशिष्यते। अच्छा आद्या पंचाक्षरा पादास्त्रयः सप्ताक्षरः पुनः पंचपञ्चाश्च षष्ठश्च द्वौ तु पादौ षडक्षरौ पंचाक्षरौ तदन्तौ च तेषां भावो निगद्यते वस्य चतुश्चत्वारिंशत् मन्त्रस्य त्रिष्टो मन्त्रस्य अष्टौ पादाः अनुलोम विलोम इति क्रमेण प्रथम तृतीय पंचपञ्चाक्षरः चतुर्थः सप्ताक्षरः
पंचमः षडाक्षरः और एवं सप्तमः पंच पंच सप्तमः अष्टमः पंच पंचाक्षरः वर्तते। अस्य विलोमतः जपे कस्मिन्नस्य कति पादाः सन्ति अस्मिन् तिष्ठुपमन्त्रे और कस्य पादे कानि अक्षराणि भवन्ति तो इत्येव ज्ञात्वा अस्य विलोमतः पदशः विलोमतः पाठः क्रियते। पठ्यतां येषु जी स्वामीचरण आद्यं ज्ञानेन्द्रियं कार्मं द्वितीयं पांचभौतिकं तृतीयं धातवः सप्तः चतुर्थं वर्णशब्दिकं षड्रमया पंचमं स्यात् षष्ठः सात्पौचिको मदः सप्तमाष्टाष्टमः पादः शब्दाद्यं वचनादिकं सांगाः सप्रतिपत्तिकः स गुरुपदद्वन्द्व प्रणाम क्रियो जाप्यो अत्यादि सदन्तको अन्तुगतो वर्णप्रतीपस्तथा गुरुवादेश विधानतश्च विधिवत् ध्यातो मनोर्मन्त्रेण तत्तत्तादिस्माप्तये किलो विपद्भान्तौ गवानुदयः अनुलोम जपे अंतो विपद्रूप अंधकारस्य अयं मन्त्रः भानुवत् सूर्यवत् तस्य अपाकरणं करोति भान्तस्य किन्तु विधिवत् यदि गुरुणा सकाशात् प्राप्तं स्यात् चेत् तो अस्य प्रथमक्रमे किं भवति अस्य प्रतीकं पादाष्टकस्य पादाष्टकानां प्रतीकं किं भवति पारमार्थिकं रहस्यं भवति जातवेदसे सुनवाम सो जातवेदसे सुनवामसो मम रातीय तेभ्यः प्रथमेन पंच ज्ञानेन्द्रियाणि पंच कर्मेन्द्रियाणि पंच महाभूतानि एतेषां ग्रहणं भवति। जातवेदसे इत्यनेन पंच ज्ञानेन्द्रियाणि सुनवामसो इत्यनेन कर्मेन्द्रियाणि ममारातीय इत्यनेन पंच महाभूतानि। सप्ताक्षरात्मक चतुर्थपादेन तोनिदहाति वेदः अनेन त्वग्रक्तमांसभेदः अस्ति मज्जा शुक्ल इति सप्तधातवः। षडाक्षरात्मक पंचमपादः सनः परिषत् अत्र परिषदति इति रेफः उपरि यः रेफः वर्तते शकारस्य तस्य विच्छेदः परिषत् पर्यग्रे शत् एवं विच्छेदः भवति। परिषद बुभुक्षा पिपासा शोकमोह जरा मृत्यु षडूर्मयः। षडक्षराणां तिदुर्गाणि विश्वा परिषत् तिदुर्गाणि विश्वा य अस्य अतिदुर्गाणि विश्वा इति स्थाने परिषद अत्र दकारे हलन्तं नास्ति। परिषद तिदुर्गाणि विश्वा 1 2 3 4 5 6 पादाः तो एभ्यः षडक्षरेभ्यः शुक्लधातु निष्पन्ना मज्जास्ति स्नायुरक्त मांस त्वक् मांस शोणित इत्यादीनां षट्कोशानां ग्रहणं भवति। पंचाक्षराणां सप्तपादः नावेव सिन्धुम् इत्यनेन पंचतन्मात्राणां शब्दस्पर्शरूपरसगन्धानां ग्रहणं भवति। पंचाक्षराणाम् अष्टमः पादः दुरितात्यग्निः वचनादानगमनविसर्ग आनन्द एतेषां कर्मेन्द्रियाणां व्यापाराणां ग्रहणं भवति। प्रतिलोमक्रमेण पंचपञ्चाक्षरयुत गणित्यतारिन्दु धुन्सि न्ववेन नावेव सिन्धुं सुन्धि स न्ववेन अस्य विपरीतं तथा श्वावीणीर्गादु दुर्गाणि विश्वा श्वावीणीर्गादु प्रथम पादत्रयेभ्यः ज्ञानेन्द्रियाणि कर्मेन्द्रियाणि पंचमहाभूतानि और तिदरी तिदशरिवनः नः परिषदति तिदशरिवनः इभ्यः सप्ताक्षरेभ्यः चतुर्थः पादः सप्तधात्वात्मकः अर्थात् सप्तधातुः शुक्ल मज्जा अस्ति मेदः मांस असृक् त्वक् दह वेति हादनि निदहाति वेदः दह वेति हादनि एवं विपरीतं भविष्यति। अनेन भवति षडूर्मयः असना पिपाशा जरा मृत्यु और जरा मृत्यु असना पिपाशा अन्यत् षडूर्मयः कानि सन्ति शोकमोह असना पिपाशा जरा मृत्युः एतेषां ग्रहणं भवति। तो तदनन्तरं पंचपञ्चाक्षरयुतानां सोमवानसु सुनवाम सोमवानसु विपरीतं सोमवानसु और
जातवेदसे सेदवेतजा सप्तम अष्टम पदानां शब्दादि वचनादि रूप मन्यन्ते शब्दादि वचन शब्द स्पर्श रूप रसगंध वचनादि वचनादान गमन विसर्ग आनंद इत्यादि पंच पंच कृत्वा इत्येव भवति अनुलोम क्रमेण प्रपंच सार तंत्रस्य आद्यं पाठः प्रतिलोम क्रमेण आद्यम् इति स्थाने स्थाने गणीयाद्यं पाठः मन्यते नो चेत तो कथं भविष्यति गणित्यरादि दुरिताचगनि गणित्यदारिदु धुंसिवनेन नावेव सिन्धुं धुंसिवनेन श्रविणी श्रविणी निरगादु दुर्गाणि विश्वा श्रविणी निरगादु नः परिषदति तिदशरिपनः स स इति पृथक् पठनीयम् निदः अतिवेदः दो वेतिहा धनी ममराति यतो तो यदीरा मम सोमवानसु सुनवाम सोम सोमवानसु जातवेदसे सेदवेतजा तो एवं पदशः विलोम पाठेन अस्य अस्त्रं निर्मीयते यदा ब्रह्मास्त्रं पाशुपतास्त्रम् आग्नेयास्त्रम् एवं जातवेदस अस्त्रं त्रिष्टुपास्त्रं विलोम जप विधिः कथं स्यात् सांगस्य प्रतिपत्तिकः सद्गुरु पदद्वन्द्व प्रणाम क्रियो जाप्योत्यादिशतन्तकोऽन्त विगतो वर्णप्रतीपस्तदा गुरुवादेश विधान तस्य विधिवत् ध्यातो मनुर्मन्त्रिणा तत्तत् कार्य समाप्तये खिल विपत् तान्तौ गभानोदयः एवं गुरुः प्राज्ञापितः गुरोः पदद्वन्द्वयोः प्रणामादिकं विधाय तस्य अनुमत्या प्रतिजपं देवता रूपो गुरुर्मनसा नमस्कार्यः प्रतिजप एक बारं जपते सति पुनः गुरोः मंत्रयतु ये यथा देवे तथा गुरौ तस्य ते कथिता यरता प्रकाशन्ते महात्मनः यस्य किं वर्तते मन्त्रः श्वेताश्वतरश्रुतिः वर्तते यस्य यस्य देवे पराभक्ति यथा देव तथा गुरु तस्य कथिता यरता प्रकाशन्ते महात्मनः महात्मभिः तस्य कृते तो अस्य विपरीत प्रयोगः अपि गुरोः सकाशात् एव अधिगम्य गुरोः सकाशात् एव गुरोरनुज्ञातः अस्य विपरीतस्य जपः कुर्यात् नो चेत् साधारण पदवाक्यरीत्या तु पदवाक्यरीत्या किमपि वैशिष्ट्यं नास्ति तत्र यथा विमतम् अस्य विच्छेदं कृत्वा यदि जप्यते तस्य महती विनष्टिर्भविष्यति तद् विपरीतं शास्त्रोक्तं विपरीतं विलोमपाठः न भविष्यति तत्र पुनः गुरुक्रम एव अनुसर्तव्यः तो अस्य विपरीतस्य विलोमस्य जपः जप विलोम जप एव अस्त्रक्रिया इति पुरा प्रोक्तम् अस्त्रक्रियार्थं विनियोग विपरीतं भवति तो ब्रह्मास्त्र अस्य साधनं प्रायशः शत्रुनिग्रहार्थं भवति यथा ब्रह्मास्त्रस्य भवति तथैव त्रिष्टुपास्त्रस्य अपि विनियोगः शत्रुनिग्रहाय एव क्रियते अस्य अग्रे श्वः अध्येष्यामः किञ्चित् ऋजुविमर्शिनी अस्य अवलोक्यते यः अस्माभिः सर्वनामनि नित्यया इति पर्यन्तम् अधीतं शिवे सूक्ष्मे नामधाम न विद्यते इति पर्यन्तम् अधीतं ह्यः तो शक्त्या विना अधुना शक्तिराहित्ये सत्यस्य बहुदोषदुष्टत्वं दर्शयति इति यावत् अस्माभिः यः अधीतम् अद्य धाम नाम नाम इति प्रसिद्धं तत्र नामादिषु शिव महेश रुद्र इत्यादि इत्यादीनामपि एकेषाम् अर्थेन सन्धायिका चित्शक्तिः यदि न स्यात् तर्हि शिवस्य कश्चित् नाम इति तद्रथघोषादिवत् समुद्रघोषादिवत् वैयर्थ्यम् एव एतेषां स्यात् केवलं शब्दमात्रं ध्वनिमात्रम् एव तावत् स्यात् स्थानप्रकाशानुभव उन्मेष उद्यन्त्यता सिद्धिः इत्यर्थः भवति नाम परिस्फुरात्मक शाक्तं तेज इति यावत् भवति धाम तो केषाञ्चित् मध्ये ये सौर आग्नेय सौर और चांद्र सोम एतेषामेव धाम इति संज्ञा भवति एवं इयमित्येवं रूपेण कश्चित् वस्तुविशेषो ज्ञातो भवति
सत्वस्य स्वभावः स तद्विशिष्टः सदा भवति सैव शक्तिरिति वयं मन्यामहे। अत्र चतुर्वर्षिणीकारः कथयति कि कश्चित् वस्तुविशेषः एवं रूपेण यद् ज्ञातं भवति स तस्य स्वभावः। अर्थात् इहापि शब्दस्य अर्थेन सम्बन्धः नित्यं भवति। यथा गौ गंगा इति यद्य गंगा दशहरा वर्तते तो गम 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 इति शब्दं कुर्वती गच्छति कुर्वाणा गच्छति इति गंगा तो गम गमन स्वरूपत्वात् भवति गंगा। एक केनचित् इदानीं गंगायां बन्धादि प्रसंगे केनचित् अभियुक्तेन एवं प्रत्याक्षिप्तं यदि गंगाया यदि क्वापि अवरोधः स्यात् तो तस्य गंगा इति नाम एव नावशिष्येत। तस्य ये विद्युत परियोजना इत्यादिषु यत्र गंगायाम् अवरोधः क्रियते तो यत्र अवरुद्धा तत्र गंगा एव न भविष्यति। कथं न भविष्यति? यतोहि वस्तुविशेषो येन ज्ञातो भवति एवं इत्येवं रूपेण कश्चित् वस्तुविशेषो ज्ञातो भवति तो गमनक्रिया गमनशीलत्वात् गंग गंग ध्वनिपूर्वकं गच्छति इति गंगा इति व्युत्पत्त्या तस्य स्वभावः गमन स्वभावत्वात् गंग गंग ध्वनन इति अपि स्वभावः भवति। नदी इति नादपर्यायः नदी भवति। योगिभिः अन्तर्मुखतया नादानुश्रवणं क्रियते सा एव नदी स एव नादः नदी इति रूपेण बहिः बहिः स्थूले सन्दर्भे स नाद एव नदी इति रूपेण दृश्यते। अम्बी तमे नदी तमे देवी तमे सरस्वती इति एकः मन्त्रः वर्तते। अम्बि तमे नदी तमे देवी तमे सरस्वती अप्रशस्ता इव स्मसि प्रशस्ति मम मनस्कृति इति वैदिकं वेदीति श्रुतिः वर्तते। सत्वस्य स्वभावः सतद्विशिष्टः सदा भवति सैव शक्तिरिति वयं मन्यामहे। ऋजुवर्षिणीकारमते सा एव अस्य शक्तिः भवति। अस्य तद्वैशिष्ट्यं स्वभावतः यद् वैशिष्ट्यं स एव वैशिष्ट्यं तदैव वैशिष्ट्यं तस्य शक्तिः। तदभावे तस्य ज्ञातत्वं न संभवति। तत्तिष्ठतु और ज्ञातत्वं तिष्ठतु ज्ञातत्वपक्षेपि शिवस्य प्रयोजनाभावं दर्शयति ज्ञातेनापि। यदि शक्तिं विना नाम विना धाम विना अपि शिवः यदि ज्ञातं स्यात् यदा कथञ्चित् तव तत्त्वं न जानामि कीदृशोऽसि महेश्वर यादृशोऽसि महादेव तादृशाय नमो नमः। तत्र नाम धाम ज्ञानम् अन्तरेण अपि यदि शिवस्य यथा कथञ्चित् बोधः स्यात् चेत् तत्रापि अर्थसामर्थ्यात् तच्च न संभवति। महेशानि इत्यामन्त्रणं शक्तिव्याप्तिपरामर्शकसूचकम्। अशक्तः शिवः इति एतत् पक्षन्यासेऽपि तद्विकासोपन्यासेन इति तात्पर्यम्। शर्म शिवशक्तिसामरस्यात्मकं शर्म। ये शर्म परिपूर्णाहंता परामर्श इति लक्षणम् अकृत्रिमं सुखम्। परिपूर्ण पराहंता अमर्ष स्थिति लक्षणम् अकृत्रिमं सुखं भवति शर्म। कर्म भवति आभासन रक्तिविमर्शन बीजावस्थापन तद्विलापनात्मकम् इति ये पंचकृत्यं तथापि तदवद पंचकृत्यानि करोति इति प्रतिविज्ञाहृदये अग्रे ये पंचकृत्यानाम् उल्लेखः एवं भवति। तो शर्म कर्म और ध्यानम् अशक्तः शिव इत्यंगीकृतो ध्यान समाधान वीलायां महानंदो दधि निमग्नानां ये महायोगिनां विश्वात्मैक्यात्म शिवशक्ति सामरस्य महाहरदरमणं तत्र मनसः स्त्रीकरणं च न भवति। अर्थात ये तत्र लट लकारः लट इत्यनेन न भविष्यति इत्यस्य अर्थः। कथं? यदि शक्तिविधुरः शिवः तर्हि एवं एतेषाम् अपि एतानि अपि न संभविष्यन्ति। प्रविश्य परमार्गान्तः सूक्ष्माकार स्वरूपिणी कवलीकृतनिःशेषा बीजाङ्कुरतया स्थिता। एतावता अस्माभिः अधीतम्। तो तदनन्तरं शिवाविनाभावभूता शक्तिः जगदग्रसनरूपिणी तत्र पुरा प्रोक्तम् आसीत् विसरदशायां भवति शक्तिः और प्रसरदशायां भवति शक्तिः विसरदशायां भवति शिवः।
वामा शिखा ततो ज्येष्ठा शिंगाटाकारतां गता। वामा ज्येष्ठा श्रृंगाट रौद्री परमेशानी जगदग्रसु। वामा ज्येष्ठा रौद्री इति श्रृंगाटकं त्रिकोणाकारतां प्राप्ता सा शक्ति ही शिखा श्रृंगाटक और संहार करती। ये शिखा इति पदेन किमपि वैशिष्ट्यं वर्तते यद्वा कस्मिंश्चित् मातृकायां शिखा इत्यस्य पाठः शिवा इति पाठः समीचीनं प्रतीयते। वामाशिखा इत्यनेन तु सम्यक् संगतिः न लगति। मन्येभ्यः यादृशः पाठः स्वीकृतं तच्च अस्माभिरपि स्वीकार्यं। वामा शिवा ततो ज्येष्ठा। वामा तदनन्तरं शिवा वामा ततः ज्येष्ठा ततः शृङ्गाटकतां गता रौद्री परमेशानी जगदग्रसनरूपिणी अर्थात वामा शिवा सृष्टिकर्त्री, ज्येष्ठा स्थितिकारिणी, रौद्री संहारकारिणी। कवलीकृतनिःशेष बीजाङ्कुरतया स्थिता बीजं कारणम् अंकुरं कार्यम् एवं अवस्थाद्वयेन शब्दिता तदुक्तं रहस्यं श्रीगुरुप्रवरेण अवस्थायुगलं चात्र कार्यकर्तृत्व शब्दितम्। अत्र अवस्था कार्यत्वम् और कर्तृत्वं कर्तृत्व इति नाम्ना अवस्थायुगलम् अभिप्रेतं। कार्यता क्षयिणी तत्र कर्तृत्वं पुनरक्षयम्। तो कार्यरूप या अवस्था भवति सा क्षयिष्णु सा क्षयिणी भवति। तस्य क्षय तस्याः अवस्थायाः क्षयः भवति और अक्षय कर्तृत्वं तत् यथावत् भवति। कुलस्थानागतमूलाधाराद् अकुलस्थानगतपरमशिवं प्रति उल्लसन्ति इयं महाशक्तिः परावागात्मा। मूले परावाग् भवति स एष जीवो विवरप्रसूतिः यद्वा यासा मित्रावरण सदना तुच्चरन्तीं त्रिषष्टिं वर्णान्नत्र प्रकटकरणै प्राणसंगात् प्रसूतां तां पश्यन्तीं प्रथममुदितां मध्यमां बुद्धिसंस्थां वाचं वक्त्रे कर्णविशदां वैखरीं च प्रवृत्ति। कुलस्थानगत मूलाधाराद् कुलस्थानं भवति कुलसहस्रारम् अकुलसहस्रारं मूलाधारे तत्र मूलाधाराद् अकुलसहस्रारं परशिव अर्थात अधःसहस्रारम् आरभ्य ऊर्ध्वसहस्रारपर्यन्तं परमशिवं प्रति उल्लसन्ति विकासं प्राप्नोति। अन्यथा महाशक्तिः परावागात्मा विश्ववैचित्र्यम् अभिभासयिषु विश्ववैचित्र्यं। विश्वे यत्किमपि विश्वे वैचित्र्यं नानात्वं नीलपीत सुख प्राण इत्यादि वैचित्र्यं विश्वस्मिन् वर्तते तस्य अवभासयिषु एवं विधां संज्ञां लभता संज्ञानां वामा ज्येष्ठा रौद्रा इत्यादि संज्ञां प्राप्नोति। वामा तत्त्वानि वमति वमनात् वामा सृष्टिकर्त्री। और अत्र अभियुक्त वचनम वान्तं यया निशं सर्वं महदादि प्रभेदकम। वान्तं छर्दितम अनिशं सर्वं महदादि प्रभेदकम। महत् ब्रह्मणो व्यक्त व्यक्तात् महत्मतो अहंकार अहंकारात् पंचतन्मात्राणि पंचतन्मात्रेभ्यो अखिलं जगत् तत्र पंचीकृत अपंचीकृत पंचमहाभूत अहंकार त्रिविध अहंकाराः अपंचीकृत पंचमहाभूतानि पंचीकृत पंचमहाभूतानि इति क्रमेण पृथ्वी पर्यन्तानां या पर्यन्तं यया पर्यन्तानां यया वमनं क्रियते। सृष्टिः यया सृष्टिः क्रियते कटाहादिशिवान्तन्तं यद्ग्रासाद् ईश्वरीं नुमः। यस्य यद्ग्रासात् ब्रह्मांडादिशिवान्त कटाहादि शिवान्तान्तं ब्रह्मांड कटाहम् आरभ्य और कटाहादि शिवान्तं यत्तद्ग्रासात् ताम् ईश्वरीं नुमः। अथवा संसार प्रत्यनीक भूता शक्तिः। संसार प्रत्यनीक भूता शक्तिः शक्तिः संसारस्य संवरणं करोति अनीक संसारं प्रति अनीक भूता शक्तिः। शिखा तेजोरूपिणी। तो अत्र शिवा इति पद इति स्थाने शिखा एव पदम् ये ऋजुविमर्शनिकारेण शिखा एव पदं स्वीकृतं। शिखा तेजोरूपिणी विश्वग्रसनशीला संविद इत्यर्थः। भर्गशिखा शिखैव इति तन्त्रान्तरेषु वचनं प्राप्यते। विश्वग्रसनशीला संविद इत्यर्थः। ज्येष्ठा विश्वोदय प्रसर भूमिम्
अत्र वामा ग्रमणम और ज्येष्ठा विश्व उदय प्रसर भूमि सृष्टा ये स भगवान सृष्टेदम जगत तस्य च स्थितिम चिकीर्षु। यदि भगवान केवल सृजति एव नहीं तो तस्य स्थितिम चिकीर्षु विश्व उदितस्य विश्वस्य प्रसर भूमि हेतुभूता भवति ज्येष्ठांबिका श्रृंगाटकाकारतां गता इत्यर्थः। श्रृंगाटकः त्रिकोणः, तो ये श्रृंगाटक त्रिकोणम भवति त्रिकोणम ये श्रृंगाटकम यदि त्रिकोणाकार एव श्रृंगाटकः सिंहाड़ा इति देशभाषायां तस्य त्रिकोणसदृशम् एव भवति। इयमेव प्रकृता चित्शक्तिः स्थितिश्री संहारकारी सृष्टि संग्रहित स्थिति सृष्टिकरी त्रिकोणात्मतां प्राप्ता गता। रौद्री इत्यादिकः प्रकृताया एव शक्तेर्विशेष द्योतकः। रौद्री अंबिका इति प्रकृताया एव शक्ते अर्थात वामा ज्येष्ठा इत्यस्यैव विशेष द्योतकः। जगतः चित्पदे निरोधनात् द्रावणात् रुद्रः रौद्री। निरोधनम और द्रावणम यया क्रियते सा भवति रौद्री और तद्विभूतिमयी रौद्री चितिशक्ति। तो जगतः चित्पदे चैत्य रूप जगते चित्पदे प्रविलापने निरोधनम करोति द्रावयति तस्य नाम भवति रुद्रः। तस्य रुद्रस्य विभूतिमयी शक्तिः चितिशक्तिः भवति रौद्री इति नामधेया। परेशानी इत्यामन्त्रणं महाविभूतिमयं संविदः स्वानुभवसिद्धम् इति श्रोत्रिजनं प्रतिबोधयति। तो सा परेशानी अत्र परेशानी क्वचित् यदि सम्बुध्यन्तं तर्हि परेशानी इति परम ईशानी। ये परेशानी देशभाषाया परेशानी नास्ति। क्यों जी बॉबी जी, ये परेशानी भवति असमंजसा तादृशी परेशानी अत्र नास्ति। परेशानी नाम परा च ईशानी इति परेशानी इत्यामन्त्रणं महाविभूतिमयत्वं संविदः स्वानुभवसिद्धम् इति श्रोत्रिजनं प्रतिबोधयति। जगद्ग्रसनरूपा सृष्ट्यादिक्रमात्मकम् अपि जगद्ग्रसित्वा। तो ग्रसनं भवति केवलं जगत् तत्र कार्यरूपस्य एव जगतः ग्रसनं न भवति। सृष्ट्यादिक्रमात्मकं यत् जगत् तस्य ग्रसनं भवति। सृष्टिः तत्र तत्र भवति संहारस्य अभिग्रसनं स्थितेरभिग्रसनं सृष्टेरभिग्रसनं त्रिश्रीणाम् अत्र क्रमस्य ग्रसनं भवति। जगद्ग्रसित्वा सर्वं स्वात्मतया आद्याशक्तिः प्रकाशयति इति भावः। आद्याशक्तिः स्वस्मिन् सम्पूर्णं समारूप्य विश्वग्रसनं विश्वम् अलङ्ग्रास तर्हि प्रोक्तम् अलङ्ग्रासः कवलीकृतं विश्वजातं कवलीकृत्य या शक्तिः अवशिष्यते भासते तादृशी भवति तद्भवति जगदग्रसनम्। अत्र अर्थरत्नावलीकारस्य मतेपि अवलोकयामः तात् अन्य अर्थरत्नावलीकारेण शिवः शिखा इति पदं स्वीकृतं यद्वा शिवा इति पदं स्वीकृतं। वामा शिवा अर्थरत्नावलीकारेण शिवा इति पाठः स्वीकृतम्। वामा शिवा तथा ज्येष्ठा जगदङ्कुरताङ्गता रौद्री तु परमेशानी जगदग्रसनरूपिणी इत्येतस्य व्याख्या वामा शिवा। बीजस्य प्रथमाङ्गररूपेण स्थिता या शक्तिः विमर्शशक्तिः साग्रभागेन कुटिलीभूय बिन्दुदक्षिणेन ईशानान्तं गता सा रेखा वामा शक्ति। अत्र अग्रभागेन कुटिलीभूय बिन्दुदक्षिणेन ईशान्तम् अत्र अस्य सङ्केतः अपि वर्तते। वामा ज्येष्ठा रौद्री इत्यादीनां सङ्केताक्षरैः लिप्यक्षरैः अस्य लिप्यक्षराणि न भवन्ति। तो कूटाक्षरेपि अग्रभागेन कुटिलीगता एवं कौटिल्यं भवति। कौटिल्यं हलसदृशम् और दक्षिणभागे तस्य बिन्दुः। तो बिन्दुदक्षिणेन ईशानान्तं गता सा रेखा वामाशक्तिरूपा। तत्र एका रेखा ऋजुः वर्तते अपरा रेखा किञ्चित् हलाकृतिः अग्रे बिन्दुः दीयते सा रेखा वै वामाशक्तिरूपा। तथा ज्येष्ठा भी भवति। बिन्दु ईशानगता रेखा पुनः कुटिलीभूय बिन्दु पश्चिमाम् आग्नेयं गता ज्येष्ठा भवति। पुनर्वामेन पुनर्ग्रथनाति कुटिलीभूता त्रिकोणादि विवेक्षया अपि एवं शक्यते एवं व्याख्यातुं शक्यते। बिन्दु ईशानगता रेखा पुनः कुटिलीभूय बिन्दु पश्चिमाग्नेयं कुटिलं नाम वक्त्रं
वक्रीभूत। बिंदु पश्चिमाम नायम गता ज्येष्ठा और बिंदु पश्चिमम आग्नेयम गता ज्येष्ठा पुनर्वामेन पुनर्वामेन बिंद्वग्र प्रथमांकुर मिलिता यदा तथा रौतरी रूपा भवति अर्थात इतः दक्षभागे तदनन्तरं अपने कोणे ईशानभागे तदनन्तरं पुनः बिंदु ईशानगता पुनः कुटिलीभूय बिंदु पश्चिमाग्नेयं गता बिंद्वग्र प्रथमांकुर रेखां मिलित्वा रौद्री शक्तिर्भवति। इत्थं गता सा विमर्श शक्तिः प्रथमांकुर रूपा कुटिलाकारा भवति। त्रिकोणाकार शृंगाटकाकार शृंगाटाकार त्रिकोणाकार शृंगाटम त्रिकोणम भवति। अच्छा जी। एतदभिप्रेतं शास्त्रादौ यदेकादशमाधारं स्मर्यते केनचित् ये अस्य सर्वादौ अस्माभिरधीतमासीत् यदेकादशमाधारं बीजं कोणत्रयोद्भवं बीजं बीजम को ये एकादश माधारम बीज कोणत्रियम रवसा स्मरते था कौन पता है। हाँ ये सहसा न स्फुरति यदेकादशमाधारं बीजं कोणत्रयोद्भवं तामीकारा अक्षराधारम अक्षराकारां सारा सारां परात्परां प्रणमामि महादेवीं परमानंद रूपिणी। यदेकादशमाधारं बीजं कोणत्रयोद्भवं ब्रह्मांडादिकटाहंतं जगदद्यापि दृश्यते इत्यत्र सूचितम्। यह अनुक्तम यह अपेक्षितम श्री दीपकाचार्येण त्रिपुर सुंदरी दंडके सूचितम्। एक त्रिपुर सुंदरी दंड दीपकाचार्य प्रणीतम त्रिपुर सुंदरी दंडकं वर्तते। तत्र झटिति सर्वशून्यतांतरभूतौ निजेच्छा समुन्मेष समयं समासाद्य बालाग्रकोट्यंश रूपा विगर्भीकृता शेष संसार बीजा नुबधनाति कंदं कंदं तथा त्वमंबिका गीयसे। या तत्र वामाज्येष्ठा रौद्री अंबिका इत्यस्य उत्पत्तिः त्रिपुरसुन्दरी दण्डके। दण्डकस्य कश्चित् जानाति लक्षणं? चण्ड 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 सप्तचण्ड प्रपाते भवेत् दण्डकः एवं दण्डक छन्दस्य लक्षणं भवति। झटिति सर्वशून्यान्तरभूतौ निजोन अच्छा ये कहते यदि सर्वशून्यान्तरभूमौ निजिच्छा समुन्मेष समयं समासाद्य बालाग्रकूट्यंच रूपा विगर्भी कृताशेष संसार बीजानुबध्नासि कंदं तदा त्वम् अंबिका गीयसे। अस्य दण्डकस्य वर्तते। यदानीं सर्वशून्यान्तरभूमौ निजेच्छायाः समुन्मेष समयं समासाद्य बालाग्रकोटि अंशरूपा अंशुरूपा विगर्भीकृत अशेष संसार बीज रूपा तंदम अनुबधनास। संसार बीजम बालाग्रकोट्यंच बालाग्र शत तस्य भागस्य कोटिशः बालाग्र शत भागस्य तस्य भागस्य शतभागकल्पितस्य जी बालाग्र शत भागस्य तस्य भागस्य कोटिशः सहस्र शीताश्रय श्रुति वर्तते। बालाग्र तत्र महानारायणीये तु निवारशूकवत्तन्वी पीताभास्वत्यनुपमा तस्याः शिखायाः मध्ये परमात्मा व्यवस्थिता सब्रह्म तस्मिन् सर्वं व्यवस्थितं सब्रह्मा सशिवस्तहरे सेन्द्रस्तोक्षर परम सुराडृदं सत्यं परं ब्रह्म पुरुषं कृष्णमिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। तो तत्र बालाग्रकोट्यंशरूपा निवारशूकवत्तन्वी पीताभास्वत्यनुपमा इत्यादिभिः श्रुति पदेन उपलक्षिता। कोट्यंश रूप बालाग्रे बालाग्रस्य कोटि भाग बालाग्र शतभागस्य तस्य भागस्य भागशः कोटिशः तावत् सूक्ष्म रूपा विगर्भीकृत अशेष संसार बीजः। तो तस्मिन् संपूर्णं तस्मिन् सर्वं तस्मिन् सर्वं प्रतिष्ठितं तस्याः शिखायाः मध्ये तस्मिन् सर्वं प्रतिष्ठितं। तो इहापि यस्यां सर्वं प्रतिष्ठितं बीजरूपेण अनुबध्नासि कंदं तदा त्वम् अंबिका गीयसे।
तो रौद्री रूपेण इदानीं सूक्ष्मरूपं जगत् स्वयं सूक्ष्मा और स्वस्मिन् सम्पूर्णं विश्व प्रपञ्चस्य बीजं स्वस्मिन् निगृहीता यदानीं भवति भवति तदानीं भवत्याः विधानम् अम्बिका इति भवति। तदनुपरिजानित कुटिलाग्रतेजोऽङ्कुरा जननि वामे इति संस्तूयसे। तदनन्तरं परिजनित कुटिलाग्रतेजोऽङ्कुरा ईषत् प्रस्फुटित विश्वसृष्टिबीजं कुटिल कौटिल्यं वक्राकृतिः अग्रतेजो अंकुरा तस्य बीज अंकुरायमान विश्वबीजस्य जननी अंकुरस्य बीजांकुरस्य जननी भवति वामा इति नामधेया। अत्र वमनम् एव विश्वजातशाब्दी आर्थी च सृष्टिः इदानीम् अंकुरिता भवति तद्भवति अस्याः सृष्टिप्रपञ्चस्य वमनम्। तो तस्य वमनात् भगवत्याः वामा इति नाम। ततः बद्ध सुस्पष्टरेखा शिखा ज्येष्ठे इति संभाव्यते। अत्र ये छन्दस्य ये दण्डक इत्यस्य लक्षणानि अत्र न सन्ति। मन्यस्य बहवः पाठभेदाः सन्ति तेन छन्दः अवगतः। ततः बद्ध सुस्पष्टरेखा शिखा तदनन्तरं सा एव जनितविश्वबीजाङ्कुरा वामा सुस्पष्टरेखा शिखा ज्येष्ठ सुस्पष्टरेखा शिखा तस्य शिखा इदानीं सुस्पष्टरेखावती शब्दार्थयोः षडध्वप्रभ विमर्शाध्वरो विमर्शाध्व प्रकाशाध्वयोः सुस्पष्टतया पार्थक्यं यदानीं स्पष्टतरं भवति तदानीं सा शिखा ज्येष्ठा इति नामधेया भवति। यतो हि अत्र दण्डके देवी स्तूयते अत एव तदानीं भवति ज्येष्ठा इति नाम धेया। सैव शृङ्गाटकाकारतामागता तदा रौद्री इति विख्याप्यसे। सा एव वामा ज्येष्ठा रौद्री इति त्रिकोणाकारतां प्राप्ता भगवती रौद्री इति पदेन ज्ञायते इति एतावता दीपकाचार्य प्रणीत श्री त्रिपुरसुन्दरी दण्डके शिवा इति पाठः समर्थितः। अन्यत्र तु शिखा इति पाठः अर्थरत्नावलीकारेण ऋजुविमर्शनीकारेण शिखा इति पाठः स्वीकृतम्। तदनुपरिजनिता तदनु अर्धचन्द्र इति स्थितायाः बिन्दुरूपी बीजं तस्मात् परिजनित प्रथमाङ्कुररूपं रेखाग्रभागे कुटिलीभूय बीजदक्षिणेन ईशानपर्यन्तं व्याप्य स्थिता तेजोऽङ्कुररूपा वामा इति संस्तूयते। बद्ध सुस्पष्ट रेखा इति तदनुभूयोऽपि एकं त्रिकोणं चिन्त्यताम्। त्रिकोणस्य आदौ इतः भवति ज्येष्ठा तदनन्तरं ज्येष्ठायां भवति विश्वबीजं निगृहीतं तदनन्तरं वामायां विश्वबीज ईषत् अंकुरितावस्था विश्वबीजस्य भवति ज्येष्ठा रौद्री भवति। दक्षिणे त्रिकोणस्य दक्षिणे कोणे वामे कोणे तत्र रौद्री भवति। रौद्री तत्र विश्वसंहारकारिणी चैत्यप्रविलापनकारिणी ततः भवति पुनः सा आगत्य प्रथमबिन्दुं प्राप्नोति एवं भवति शृङ्गाटकं त्रिकोणं लिख्यते। तो त्रिकोणस्य त्रिसृषु कोणेषु वामा ज्येष्ठा रौद्रा अंबिका इति पाठः क्वचित् वामा ज्येष्ठा रौद्री और अंबिका भवति अष्टारकोणे। तत्र नटनानन्दनाथ मते कामकलाविलास मते त्रिकोणे भवति वामा ज्येष्ठा रौद्री अंबिका भवति अष्टाले अर्थात् अष्टवर्गात्मिका भवति अंबिका। अतो व्यष्टिसमष्ट्यात्मना व्यवस्थित पंचकारण रूप बिंदुम आविश्य गुप्त रूपेण वर्तते वर्णादिभूतो हि अकारः परमशिवः प्रकाश स्वभाव इति पाठ इति भावः। तो अतएव व्यष्टिसमष्ट्यात्मना व्यवस्थित प्रपंच कारण बिंदुम आवश्य पंचकारण रूप बिंदु पंचकारण अत्र सृष्ट्यादि पंचकृत्य विधायकत्व दिशा पंचकारणं यद्वा पंचविधं भिन्नादः बिन्दुः कारणं नाद बिन्दुः तत्पंचकारण इति अकार उकार मकार नाद बिन्दु नादः बिन्दुः नादः बिन्दुः एवं पंचकारण बिन्दुम् आविश्य गुप्त रूपेण अर्थात तम
तस्मिन् निगूढं वर्तते। अकारः अकारः परमशिवः प्रकाशस्वभावः इति भावः। अकारः सर्ववर्णाग्र्यः तर्ह्येव अकारस्य अनुत्तर इति पर्यायः। अनुत्तरः अकारः येषु निगूढः वर्तते। अकारम् आरभ्य सर्वस्वरानारभ्य षकारपर्यन्तम् अकारः सर्वं व्याप्नोति। अकारेण वा सर्वा वाक् सन्तृण्णा यथा शङ्कुना सर्वाणि वाक् सन्तृण्णानि यथा शङ्कुना पर्णानि सन्तृण्णानि एवम् अकारेण सर्वा वाक् सन्तृण्णान्। द्वितीय ताण्ड्यमहाब्राह्मणे वर्तते अकारो वै एकाक्षरा वै वाक्, तो सा वाक् अकारात्मिका वर्तते। गुप्तरूपेण वर्तते वर्णादिभूतो अकारः परमशिवः प्रकाशस्वभाव इति भावः। तदुक्तं श्रीसिद्धनाथपादैः अनचकं यत्परं ज्योतिः सर्वप्राणि हृदि स्थितम् इच्छाकुण्डलिनी तस्य नाजो नात्तेजो नादसमुद्भवः इच्छानादसमायोगात् रौद्री शक्तिरजायत आसामाधार रूपेण चन्द्रबिम्बार्धमम्बिका तस्मात् क्रमात् कुलोदयो व्यक्तिः कुलौघश्चायमुच्यते। अत्र कुलौघः इति पदं पदस्य व्याचिख्यासुः भगवान् सिद्धनाथ। ये सिद्धनाथः पृथ्वीधराचार्यस्यपि गुरुः आसीत्। केषाञ्चित् मते आद्यशङ्कराचार्य वर्याणां दीक्षानाम एव आसीत् सिद्धस्वतन्त्रानन्दनाथः। तत्र नामैकदेशग्रहणे नामग्रहण इति रीत्या सिद्धनाथपादाः एव सिद्धस्वतन्त्रानन्दनाथपादाः। अत्र सिद्धनाथः श्रीसिद्धनाथ भवतो भुवनैकभर्तुः भाषापरा परमयी निगनान्तरस्थ इति पृथ्वीधाराचार्येण स्वगुरुः श्रीसिद्धनाथः अभिष्टुतः। श्रीसिद्धनाथः यदि भगवान् आद्यशङ्कराचार्यः पृथ्वीधराचार्यस्य गुरुः सिद्धनाथः न स्यात् चेत् तर्हि आगमस्य तत्र तस्य स्तवनं एभ्यः किमर्थं कृतम्? अनचकं यत्परं ज्योतिः अनचकम् अच वर्ज्यम् अकारम् आरभ्य और गकार पर्यन्तम स्वराः यत्र न सन्ति अत्र नय समासः वर्तते। स्वर व्यंजन विना एव यत्र स्वरसतोपि नादात्मना यः स्वशरीरे नादः नदति यत्परं ज्योतिः तत् सर्वप्राणिषु स्थितम्। योगिभिः केवलं तु अन्तर्मुखतया स्वाभ्यन्तरे अनुसन्धानमात्रम् एव क्रियते, किन्तु सा ज्योतिः सर्वेषामेव प्राणिजातानां हृदये नदति ओमित्यन्तर्नदति नियतं यप्रतिप्राणिशब्दो वाणी यस्मात् प्रसरति परा शब्दतनुमात्रगर्वः प्राणापानौ गृहच्च समौ प्राणापानौ वहति च समौ किं वर्तते प्राणगृहति समौ यो मिथो ग्राससक्तः प्राणापानो वहति स समो यो मिथो ग्राससक्तः देहस्थन्तं सपदि परमादित्यमात्यं प्रपत्ति। नाद ब्रह्म रूपेण सर्वेषामेव प्राणिजातानां हृदये सा अहमहं स्फुरणात्मकः यदवा नादात्मना स्फुरति। अतएव प्रोक्तं सर्वप्राणि हृदये स्थितम् इच्छा कुण्डलिनी तस्य तेजोनाद समुद्भवः। इच्छा कुण्डलिनी तस्य पर्यायाः सन्ति तस्य तेजसः सा स तेजः नादात् समुद्भवति यद्वा तस्मात् तेजात् नादः समुद्भवति। इच्छानाद समायोगात् इच्छा कुण्डलिनी तस्य इच्छायाः नादस्य च समायोगात् रौद्री शक्तिः उत्पद्यते। आसाम् आधार रूपेण इच्छा नादयोराधार रूपेण रौद्री शक्तिः जायते और रौद्री शक्तिः चंद्रबिंबाम अर्धमंबिका प्रमाद कुलोदयो व्याप्ति कुलौघश्चायम उच्यते। आसामाधार रूपेण चंद्रबिंबार्धमंबिका चंद्रबिंबाद नाद और नादात्मिका शक्ति बिंदुआत्मिका शक्ति चंद्रबिंबार्थः बिंदु इत्यस्य पर्यायः भवति। तो जगदग्रसन रूपा इत्थम अकुल श्रृंगाटकतां गता अकुल श्रृंगाटक एव अकुल सहस्रारस्य मूलाधारे त्रिकोणं भवति। तस्यैव नाम मूल श्रृंगाटकं मूल त्रिकोणं मूलत्रिकम् आदर्शयन्तः इत्यादि श्रुतिषु अकुल सहस्रारे त्रिकोणस्य एव अत्र अकुल श्रृंगाटकः इति नाम कृतम्। विमर्शक्तिः जया समस्वाध्व प्रविलापन हेतुः
समस्त विमर्श शक्ति या समस्त अद्भुत प्रविलापन हेतु परम प्रकाश भैरवा भिन्ना स्वप्रकाशात्म भैरवा विना भावभूता सा विमर्श शक्ति जगदग्रसन रूपिणी भवति। जगदग्रसनम अर्थात अद्भुत प्रपंचम स्वस्मिन् आत्मसात करोति। ಇದು ಪ್ರಬಲಾನ್ ಘಟಚೂರ್ಣಾದಿವಿ ಮುದ್ಗರನಿಪಾತೇನ ಘಟಚೂರ್ಣನಾದಿವತ್ ಅಧ್ವಪ್ರಪಂಚಸ್ಯ ಪ್ರವಿಲಾಪನಂ ನ ಕರೋತಿ किन्तु आत्मसात करोति। यस्मात् वमति वाम तामेव रौद्री रूपं भूत्वा आत्मसात करोति। तदुक्तं सर्वा संवर्ता मंडले क्रमपद निहता आनंद शक्ति सुभीमा संवर्ता योनिमंडलम मध्यस्थलम इति। योनि संवर्त योनि मूल कारण योनि भवति त्रिकोण पर्याय। तो अत्र आदौ अनचकं यत्परं ज्योतिः कुलौघश्चाम्युच्यते कुलरत्नशास्त्रेण नानाविधिभ्यः स्वमतस्य अर्थात् शिव इति स्थाने शिखा इति स्थाने शिवैव पाठः समीचीनम् इत्यस्य उपोद्बलकत्वेन अनेन अर्थरत्नावलीकारेण तन्त्रान्तरेभ्यः बहूनि उदाहरणानि प्रस्तुतानि। एषा सा परमा शक्तिः इत्थम् अकारे बिंदु रूपे पंच अवयव रूपिणी स्थिता सा विमर्श शक्ति। तो अकारः प्राचीन शारदालिप्यक्षरे अकारे पंचकोणा भवन्ति। एक द्वि त्रि चतुः और पंच उपरि पंच। तो पंचकोणाः अकारस्य पंच अवयवाः सन्ति। तेषु पंच अवयवेषु बिन्दुरूपा विमर्श शक्तिः तान् पंचकोणान् व्याप्नोति। सा पुनस्तस्यैव बिन्दुरूपस्य द्वितीयाङ्कुररूपिणी विभज्यते यदा तदा सा एव विमर्शशक्तिः स्वावयवचतुष्टयं कूर्माङ्गवत् संकुचितं कृत्वा गुप्तरूपेण ईकाराख्यं कामकलाक्षरं प्रविक्षु परमाशक्ति एकविधा एव सति बीजोच्छूनदशायां ज्ञानक्रिया इच्छारूप त्रयबिन्दुरूपे बाह्य त्रैविध्यं गता त्रिपुरा इति नामधेया भवति। अकाराक्षरं व्याप्नुवती सा शक्तिः पुनः त्रेधा विभज्य सात्मानं विभज्य कामकलारूपेण कथम् आविर्भवति इत्यस्य रहस्यं श्वः ध्येष्यामः। ओम नमो हम पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानंदरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घन स्वात्म परमार्थावभात। नारायण। नारायण। दिवाकर जी सन्ति किम्? जी जी निर्जला एकादशी श्वः कदानीम् आरभ्यते? श्वः सम्पूर्णे दिने वर्तते अहोरात्रे। अच्छा, सूर्योदयात् पूर्वमेव प्रवृत्ता यद्वा कदाचित् विद्धा नास्ति? सूर्योदयात् पूर्वं मे प्रवृत्ता, परन्तु वास्तविक रूपेण निर्जला एकादशी भौमवासरे वर्तते। भौमवासरे नाम श्वः परश्वः। परश्वः। तो प्रताय श्वः पारणा प्रताय परश्वः एव। यस्याः एकादश्याः अधिका जाता सा अग्रिम दिवसे गह्यते। तो भवतां मते श्वः विद्धा भविष्यति? भविष्यति। तो विद्धा तु त्याज्या भवति स्मार्तेभ्यः। जी जी, परश्वः एव सर्वेभ्यः परश्वः एव। अच्छा जी, नारायण। प्रणम्यन्ते स्वामी। प्रणाम। प्रणाम स्वामी जी। नारायण। नमो नारायण। नारायण।